ग्रीष्म इद्म शरद्दविः सप्तास्यासन् परिदयः त्रिसप्त समिधकृताः देवाय जज्ञन्तन्वानः अबध्नन् पुरुषं पशुं तं यज्ञं बर्हिषे प्रोक्ष्यन् पुरुषं जातमग्रतः तेन देवा अहिजयन्तः साध्यार्ष्यश्च ये तस्माज्ञसर्वहुतः संवृतं वृषदाज्यं पशुगस्तागश्चक्रे वायुव्यान् आरण्यान् ग्राम्याश्च ये तस्माज्ञसर्वहुतः संवृतं वृषदाज्यं पशुमेदं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वान् रूपान् विचिच्य धीरः अग्रे तदब्रवन् यस्त्वैवं ब्राह्मण विद्यात् यश्च पत्न्योः अहोरात्रे पार्श्वे नक्षत्रानुरूपम् अश्विनो व्यार्तम् इष्टं मणिषाणाम् अमं मणिषाणां सर्वं मणिषाणाम् ओम शांति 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 हरि ओम।